नरसिंहसप्तकस्तोत्रम् अद्वैतवास्तवमतेः प्रणमज्जनानां सम्पादनाय धृतमानव सिंहरूपं प्रह्लादपोषणरतं प्रणतैकवश्यं देवं मुदा कमपि नौमि कृपासमुद्रं नतजनवचनरुत तत्त्वप्रकाशकालस्य दैवसहिष्णुः आविर्बभूवतरसायः स्तम्भान्नौमि तं महाविष्णुं वक्षो विदारणं यश्चक्रे हादं तमो हन्तुं शत्रोरपि करुणाब्धिं नरहरिवपुषं नमामि तं विष्णुम् रुपुहृदय स्थितराजसुगुणमेवा संविषेण करजाग्रैः दत्ते यस्तं वन्दे प्रह्लाद पूर्वभाग्यनि चयमहं प्रह्लादं प्रणमज्जनपङ्कते कुर्वन्ति दिविशदो ह्यन्ये प्रह्लाद प्रह्लादं चित्रं कुरुते नमामि यस्तमहं शरदिन्दुकुन्दधवलम् करजप्रविधारितासुराधीशं चरणाम्बुजरथवाक्यं तरसैभरुतं प्रकुर्वदहमीडे मुखेन रौद्रो वपुषा च सौम्यः सङ्कञ्चनार्थं प्रकटीकरोषि भयस्य कर्ता भयहत्वमेवेद् याख्या प्रसिद्धिर्यद संशया भूत्